श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं चत्वारिंशः सर्गः। रामसुवेलाग्रं योजनद्वयमण्डलम् उपारोहत् ससुग्रीवो हरियूतैः समन्वित हरियूतैः समन्वितः तत्वा मुहूर्तं तत्रैव दिशो दश विलोकयन् त्रिकूटशिखरे रम्ये निर्मितां विश्वकर्मणा ददर्श लङ्कां सुन्यस्तां रम्यकाननशोभितां तस्य गोपुरशृङ्गस्थं राक्षसेन्द्रं दुरासदं श्वेतचामरपर्यन्तं विजयच्छत्रशोभितं रक्तचन्दनसंलिप्तं रक्ताभरणभूषितं नीलजीमूतसङ्काशं हेमसञ्छादित ताम्बरम् ऐरावतविशानाग्रैः हृत्कृष्टकिनवक्षसं शशालोहित रागेण संवीतं रक्तवाससा सन्ध्यातपेन सञ्छन्नं मेघराशिमिवाम्बरे पश्यतां वानरेन्द्राणां राघवस्यापि पश्यतः दर्शनात् राक्षसेन्द्रस्य सुग्रीवः सहसोत्थितः क्रोधवेगेन संयुक्तः सत्त्वेन च बलेन च अचलाग्रादतोत्थाय पप्लुवे गोपुरस्थले स्थित्वा मुहूर्तं सम्प्रेक्ष्य निर्भयेनात् नान्तरात्मना तृणीकृत्य च तद्रक्षः सोऽब्रवीत् परुषं वचः लोकनाथस्य रामस्य सखा दासोऽस्मि राक्षस न मया मोक्ष्यसेऽद्य त्वं पार्थिवेन्द्रस्य तेजसा इत्युक्त्वा सहसोत्पत्य पुप्लुवे तस्य चोपरि आकृष्य मुकुटं चित्रं पापयामास तद्भुवि समीक्ष्य तूर्णमायान्तं बभाषेतं निशाचरः सुग्रीवस्त्वं परोक्षं मे हीनग्रीवो भविष्यसि इत्युक्त्वा वोताय तं क्षिप्रं बाहुभ्यामाक्षिप् आक्षिपत्तले कन्दुवत्स समुत्थाय बाहुभ्यामाक्षिपत्तद्धरिः परस्परं खेदविदिग्ध गात्रौ परस्परं शोणितरक्तदेहौ परस्परं श्लिष्टनिरुद्धचेष्टौ परस्परं शल्मलिक्षुकाविव मुष्टिं प्रहारैश्च तलप्रहारैः रत्निगातैश्च कराग्रगातैः तौ चक्रतुर्युद्धमसह्यरूपं महाबलौ राक्षसवानरेन्द्रौ कृत्वा नियुद्धं वृषयुग्रवेगौ कालं चिरं गोपुरवेदिमध्ये उत्क्षिप्य विनम्य देहौ पादक्रमाद् गोपुरवेदि लग्नौ अन्योन्यमापीड्य विलग्नदेहौ तौ पेततु सालनिकातमध्ये उत्पेतदुर्भूमितलं स्पृशन्तौ स्थित्वा मुहूर्तं त्वभिनिश्वसन्तौ आलिङ्ग्य च बाहुयोक्तैः संयोजयामास तुराहवेतौ संरम्भशिखाबलसंप्रयुक्तौ सुचेरतु सम्प्रति युद्धमार्गे शार्दूलसिंहाविव जातदंश्रौ गजेन्द्रपोताविव सम्प्रयुक्तौ संहत्य संवेद्य च तौ कराभ्यां तौ पेततुर्वै युगपद्धरायाम् उद्यम्य चान्योन्यमदीक्षिपन्तौ सञ्चक्रमाते बहु युद्धमार्गे व्यायामाक्षिमाशिक्षा बलसंप्रयुक्तौ क्लमं नतौ जग्मतुराशु वीरौ
बाहूत्तमैर्वारणावारणाभवनाभैर् निवारयन्तौ परवारणाभौ चिरेण कालेन भृशं प्रयुक्तौ सञ्चेरतु मण्डलमार्गमाशु तौ परस्परमासाद्य यत्तावन्योन्यसूदते मार्जाराविव भक्षार्थे अवतस्ताते मुहुर्मुहुः मण्डलानि विचित्राणि स्थानानि विविधानि च गोमूत्रकानि चित्राणि गतप्रत्यागतानि च तिरश्चीनगतान्येव तथा वक्त्रगतानि च परिमोक्षं प्रहाराणां वर्जनं परिधावनम् अभिद्रवणमाप्लावम् अवस्थानं स विग्रहं परावृतमपावृत्तम् अपद्रुतमप्लुतम् वप्लुतम् परावृतमपावृत्तम् अपद्रुतमवप्लुतम् उपन्यस्तपमपन्यस्तम् युद्धमार्गविशारदौ तौ विचेरतुरन्योन्यं वानरेन्द्रश्च रावणः एतस्मिन्नन्तरे रक्षो मायाबलमथात्मनः आरब्धुमुपसम्पेदे ज्ञात्वा तं वानराधिपः उत्पपात तथाकाशं जितकाशीजित क्लमः रावणस्थित एवात्र हरिराजेन वञ्चितः अत हरिवरणात् प्राप्त संग्रामकीर्तिर्निशिचरपतिमाजौ योजयित्वा श्रमेण गगनमति विशालं लङ्घयित्वा हरिगणबल मध्ये रामपार्श्वं जगाम सूनस् तत्र तत्कर्म कृत्वा पवनगतिरनीकं प्राविशत् सम्प्रहृष्टः रघुवर नृपूनो वर्धयन् युध्यर्हर्षम् तरुमृगगणै मुख्यै पूज्यमानो हरीन्द्रः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे चत्वारिंशः सर्गः।